नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शंगाय च पशुपतये च नमो उग्राय च भीमाय च नमः अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थाय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाध्याय च नमः षष्ट्याय च फेन्याय च नमः श्रीकथ्याय च प्रवाह्याय च नमः ईरिन्याय च प्रपद्याय च नमः किंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्काय च हरित्याय च नमो लोप्याय च लप्याय च नमो ऊर्म्याय च सौर्म्याय च नमः पद्नाय च पर्णशद्याय च नमोपग्रमाणाय च विघ्नते च नमः अक्किदते च प्रक्किदते च नमो वक्किरिकेभ्यो देवानागुं